सूर्यमण्डलाष्टकम् नमस्सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपम् दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यभुज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यद्रुग्यजुस्सामसुसम्प्रगीतं प्रकाशितं येन च भूर्भुवस्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनेषु पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजां प्रसिद्धम् उत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णो आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मातरयोगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्गाः यन्मण्डलं वेदविदस्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेदं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं मण्डलाष्टतयं पुण्यं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीमदादित्यहृदये मण्डलाष्टकं सम्पूर्णम्।